नाम कुमारस्य सर्वविध मंगलार्थे चतुर्विध प्राप्यते धर्म अर्थ काम मोक्ष तथा सब परिवार सुख शांति प्राप्त धर्मत्रायो अग्नि भय चौर भय अग्नि सर्प भय काल मूर्त भय नारी भय ऋण भय नाना धोता भगवत चासम प्रणाम निंदे पीते सब परिवार सुख शांति अन्य वस्तु से सुख प्राप्त विद्या बुद्धि प्राप्त दे अद्य सर्वार्थ संधि प्रसन्न प्रभकम तस्य स्वगृहे कदविंसा द्वाविंश जन्म दिवसे अद्य क्रमशः द्वाविंश जन्म दिवसे अद्य स्वगृहे सत्यान पूजा संकल्प हम दिव्य तदंग त्याग गणपत्यादि नाना देवता पूजन पंच देवता पूजन पुस्तक पठन नानादि सथा शक्ति सत्यन पूजन नानादि पुस्तक पठनादि कर्माचार्य ब्राह्मण संकल्पम गुरुभ्यः पाणिदेवाचार्य अस्मिन् संकल्प कर्मणि संकल्पमस्तु। ରଖ ପାଦିଲେ ଉଡ଼ି ଦିଅ ତଳେ ରଖ ତାପରେ ପଡ଼ିବ ଅଶ୍ୱିନୀ ସଂକଳ୍ପ ଚାଲ ଟିକେ ପକେଇ ଦିଅ ଅଶ୍ୱିନୀ ସଂକଳ୍ಪಿತ କର୍ମଣି ସ୍ଥିତିରସ୍ତୁ ଶୁଭಂ ମତୁ ଶୁଭಂ ନମସ୍କାର କରିବ। ଓಂ ଯଜାକୃતો ରମତେ ଦୈବଂ ସୁତସୁତଥୈବୈତେ ଧୂରଙ୍ଗମନୟୋତି କାର୍ଯ୍ୟୋତିରେକନ୍ଧନମେ ମନଃ ଶିବ ସଂକଳ୍ପମସ୍ତୁ। ମୁଣ୍ଡରେ ଲଗେଇ ଦିଅ, ହାତ ଟେକି ଦିଅ। ସଂକଳ୍ପିତ ହାତ ଗୋଟେ ମୁଣ୍ଡ। ଓಂ ନମୋ ବ୍ରହ୍ମଣ୍ୟ ଦେବାୟ ଗୋବ୍ରହ୍ମଣ ହିତାୟ ଚ ଜଗଦ୍ଧିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ସ୍ଥିତିରସ୍ତୁ ଶୁଭಂ ଭବତୁ ସୁଖାୟ ଭବନ୍ତୁ। ଓಂ ବ୍ରହ୍ମଣ ଦେବାୟ ଗୋବ୍ରହ୍ମଣ ହିତାୟ ଜଗଦ୍ଧିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ओम विष्णु कन्या होम कन्या होम मानस फलावतु सभाय प्रथमत पंचदेवता गणनाथ चिंतन। ओम हस्ते बाननविन्दचूड अरुणां सायम त्रिनेत्रमरसां लासिष्ट प्रियया सपत्मकरया शङ्कस्तया सन्ततां बीजपूरगता धनो त्रिशिखयुक् चक्राब्जपाशोत्पलां बृहोग्रसुविषाणरत्नकलशान् हस्ते वहन्तं भजे। ओम भूर्षागां गणपति ओम नमो गणेभ्यो गणपतिभ्यश्च नमो नमो रातेभ्यो रातपतिभ्यश्च नमो नमो कृष्णेभ्यो कृष्णपतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः। गणपति तथा आश्रम गं गणपति तथा व्यगं पादाश्रम गं गणपति तथा व्यगं पाद्यनवर्घ्यं स्वाहा। पंचामृत स्नान वसुधा पुनः शुद्ध स्नान वसुधा हृदय गंधन महस्य पुष्पाणि वसुधा नासाग्रे धूप स्वाहा। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम भूष नारायण मजी भगवान नारायण आभिहोत्रागछि यागछि यत्राधीतर्मोदतां सुजाग्रावाहन संस्थापन सन्निधान सन्निरोधं सकलगणावकुण्ठन धेनुमुद्रा महामुद्रां तद विष्णुं परं पदं सदा वसन्दशौर्याः दिव्यविक्रादत्तं मम नारायणाय नमः। पादासनः पद्ये पद्यमनसुरसर्गं स्वां जयात्मनिकं सदा सर्वाङ्गस्नानमुच्चः पुनः शुद्धरत्न स्नान सुदेकं धं नमः शिरसुतमः पुष्पाणि मुष्टधूपस्वादीपस्वाधूपदीपं सदा आत्मनः सदा नमः हस्तो प्रखाल्याः गणिनारुद्रे। ओम डिम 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 गत डिम्ब डिम्ब डम्बरूपाणो सदा यस्य वै भू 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 गत सर्पजाल हृदयं घं घं च घण्टारवं बं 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 गत बं बं नयनं कारुण्य पुण्यात् परं भं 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 गत बं बं नयनं ध्याये शिवं शङ्करम्। ओम रुद्राय नमो रुद्राय ओम त्र्यम्बकं यजामहे सुगन्धं वृष्टिवर्धनं उर्वारुकमिव बन्धनात् प्रत्यर्मुक्षमाब्दात्। ओम त्राय नमः स्वाय रुद्राय तथाभ्यं आश्रमः यथाभ्यगं पादाश्रमः यथाभ्यगं पाद्यनमर्घ्यं स्वाहा। पञ्चामृतं स्नानवसुधा पुनः शुद्धोदकं स्नानवसुधा हृदयं धनमहस्य पुष्पाणि वसुधा नासाग्रे धूप स्वाहा। चक्षुसम्यग् स्वाहा धूपदीपानुपतिः आचमनं कसुधाः हस्तगणारुद्र अम्बिके। ओम ध्यायेयं रत्नपीठे सुखकलपठितं शृण्वन्ती श्यामलङ्गीं न्यस्तिकाङ्घ्रि सरोजे शशिसकलधरां वल्लकी वादयन्तीं कल्हाराबद्धमाला नियमितविलस चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खभद्रां मधुरमधुमता चित्रकोदभासिभालां। अम्बिकाय नमः। अम्बिके अम्बिकम्बालिकानतिकस्तनसहस्रशोकसमुद्रिकं पुण्यवासिनीं सन्निधानं सन्निरोधं सकलगणावगुण्ठन मुद्रा महामुद्राः अम्बे बालिकेन महानदिकस्तन ससुता सुखसुखाम्बिलवासम्बिकाय तथावाश्रमः। तथाभ्यं पादाश्रमः तथाभ्यं पाद्यनवर्घ्यं स्वापञ्चाब्दस्नानवसुरः पुनः शुद्धस्नानवसुरः उदयं धर्मः शिरसि पुष्पाणि वसुरः नासाग्रे धूपस्वाहा चक्षुषमेव स्वाहा द्रुपदीपाण्डपदे आचमन्त सदा हस्तो प्रक्षाल्य रुद्राय। ॐ भुरुषभास्कराय चिन्तयामि। ॐ पद्माक्ष जगुमा भयदानहस्तां केयोरहारां गजकुण्डलाढ्यां माणिक्यमौळी दीननाथमीटे बन्धोककान्ते विलसत्रिनेत्रां। ॐ भूर्भुवस्वः आकृष्णिरसावर्तमानि भास्कराय ध्यान पुष्पं समर्पयामि। गतियागचमिदाग्रावाहन सन्निधान सन्निरोधं सकलगुणा वैकुण्ठ धेनु महामुद्रा। ओम आक्षुषावर्तमान विहेशमूर्तिमतिं च हिरण्य सवित्रतनाथ प्रजापति भुवनान् वस्वा वस्राज भास्कराज धाव्याश्रम पदाश्रम भास्कराय धाव्यं पादेन वर्गीयं स्वाहा। पञ्चामृत स्नान वसु पुण्यः शुद्धरत्न स्नान वसुवति नमः शिरसि पुष्पाणि वसुनासग्रे धूप स्वाहा चक्षु समेपदीपं स्वाहा धूपदीपान् प्रति आचमन कसदा हस्तप्रक्षाल्य अद्य सत्यनारायण ध्यायते। ॐ भुलेन्दीवरलोचनं नवघनं श्यामाभिरामं लसत् चकोराब्जारिगतं सीताब्जनिलयं कान्त्या जगन्मोहनं केयोराम्बरकङ्कणोमिकमणिं श्रीवत्सहारज्वलं विश्वेशं कमलाविलासनिलयं श्रीवासुदेवं भजे। कृष्णाय गोविन्दाय भजन्नवल्लभाय नमः सत्यनारायणाय ध्यान पुष्पं समर्पयामि। नमः श्राविमोपचामि मम देव गृहाणं परमेश्वर। विजिता भक्त्या भक्तकल्याणहेतवे। हनुमान कल्याण कृष्णाय गोविन्दाय कृष्ण सत्यनारायण आसन आसन पंचपुष्पाण आसन पद्ममुद्रा पदसेदे जलधारं दत्त्वा मुखप्रच्छन्नमस्त्रमुदर्शकं सार्गपचार मम देव गृहाणं परमेश्वर यानि विद्या विश्वकल्याण जजमान कल्याण आसन स्वागत अर्चन। कल्पया देवदेवेश मदग्रे सन्निधि भवतस्सते परमेशानि स्वागते स्वागत विभो। भर्वसके कृष्णाय गोविन्दाय गोविन्दवराय नमः स्वागतम स्वागतम मुद्रां पदसति जलधारं दद्यातं भवत्सन् वस्त्रं प्रदर्श्यत गन्धेन वासुष्टाय बन्धेन करपुष्टिविदाय वामे नमस्कार उपचामि मम देव गृहाणा परमेश्वर। मया निवेदिता भक्त्या जजमान कल्याण यासन स्वागत। अस्मदकनिर्मलं च सर्वसौगन्धसंयुक्त पादप्रक्षालनाथाय दत्तं देवते गृह्यताम्। गोविन्दा गोविन्दवराय नमः भगवते सत्यनारायणाय पाद्य पाद्य समर्पयामि। पाद्य मुद्रां प्रदर्शयति जलधारं दद्यातं भवत्सन् वस्त्रं प्रदर्शयते गन्धेनाकरपुष्टिविधाय वाम नमस्कार। ओमुपचारमिमं देव गृहाण परमेश्वर मया निवेदिता भक्त्या जजमान कल्याण हेतवे। अमर्घ्य गृहाण देवेश गन्धपुष्पाजति सह करुणाक्रमे देव गृहाणार्घ्यमस्तुते। ओम कृष्णाय गोविन्दाय सत्त्वस्तर्घ्यं समर्पयामि। अर्घ्यं मुद्रां प्रदर्शयति जलधारं दद्यात मुखलक्षणवस्त्रं प्रदर्शयते गन्धेनाकरपुष्टिविधाय मामे नमस्कार। ओमुपचारमिमं देव गृहाण परमेश्वर मया निवेदिता भक्त्या जजमान कल्याण हेतवे। कृष्णाय गोविन्दाय गोविन्दवराय नमस्ते। ओम सर्व।